श्रीविष्णुसहस्रनामस्तोत्रम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अस्य श्रीविष्णुदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः, अनुष्टुपछन्दः, श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता, अमृताशुद्भवो भानुरीति बीजं, देवकीनन्दनस्रष्टेति शक्तिः, उद्भवः क्षोभणदेव इति परमो मन्त्रः, शङ्खभ्रूनन्दकी चक्रीति कीलकं, शारङ्गधन्वा गदाधर इत्यस्त्रं, रथाङ्गपाणिरक्षोभ्य इति नेत्रं, त्रिसामासामघः सामेति कवचम्, आनन्दं परब्रह्मेति योनिः, ऋतुः सुदर्शनः काल इति दिग्बन्धः, श्रीविश्वरूप इति ध्यानं, श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः। ॐ शिरसि वेदव्यासऋषये नमः, मुखे अनुष्टुपछन्दसे नमः, हृदि श्रीकृष्णपरमात्मदेवतायै नमः, गुह्ये अमृताशुद्भवो भानुरीति बीजाय नमः, पाद्योर्देवकीनन्दनः स्रष्टेति शक्तये नमः, सर्वाङ्गे शङ्खभ्रूनन्दकी चक्रीति कीलकाय नमः, करसम्पुटे मम श्रीकृष्णप्रीत्यर्थे जपे विनियोगाय नमः इति ऋष्यादिन्यासः। ॐ विश्वं विष्णुर्वषट्कार इत्यङ्गुष्ठाभ्यां नमः, अमृताशुद्भवो भानुरीति तर्जनीभ्यां नमः, ब्रह्मण्यो ब्रह्मकृद्ब्रह्मेति मध्यमाभ्यां नमः, सुवर्णबिन्दुरक्षोभ्य इत्यनामिकाभ्यां नमः, निमिषो निमिषस्त्रग्वीति कनिष्ठिकाभ्यां नमः, रथाङ्गपाणिरक्षोभ्य इति करतलकरपृष्ठाभ्यां नमः। ॐ विश्वं विष्णुर्वषट्कार इति हृदयाय नमः, अमृताशुद्भवो भानुरीति शिरसे स्वाहा, ब्रह्मण्यो ब्रह्मकृद्ब्रह्मेति शिखायै वषट्, सुवर्णबिन्दुरक्षोभ्य इति कवचाय हुं, निमिषो निमिषस्त्रग्वीति नेत्रत्रयाय वौषट्, रथाङ्गपाणिरक्षोभ्य इत्यस्त्राय फट्। श्रीकृष्णप्रीत्यर्थे विष्णोर्दिव्यसहस्रनामजपम् अहं करिष्ये। ध्यानम्। क्षीरोदन्मत्प्रदेशे शुचिमणिविलसत्सैकतैर्मौक्तिकानां मालाक्लृप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दिनः पुनीयादरिनलिनगदाशङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यो च नेत्रे कर्णावाशा शिरोद्यर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगोभोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटिकुण्डलं सपीतवस्त्रं सरसीरुहे क्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत्। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे। नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाशुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चया नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यंश यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरैश्चैन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप तथा देवो भगवान् देवकीसुतः। अमृताशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामारुधयं तस्य शान्तर्थ्यविनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वशर्वशिवस्थाणुर्भूतार्दिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूशम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः। अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युत। वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसुमना सत्यसमात्मा सम्मितः समः। अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिश्रवः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपः। सर्वगः सर्वविद्वानु विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूह चतुर्द्रष्टश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशु अमोघः शुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्य सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक्। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः। मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धान्ता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा। गुरुर्गुरुत्तमो धाम सत्यसत्यपराक्रमः। निमिषो निमिषस्त्रग्विवाचस्पतिरुदारधिः। अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दनः। अहः संवर्तको वह्नि अनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुग्विभु। सत्कर्ता सत्कृतः साधु जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः। सिद्धार्थसिद्धसङ्कल्पसिद्धिदः सिद्धिसाधनः। वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृताशुद्भवभानुशशबिन्दुः सुरेश्वरः। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदप्रभुः। युगादिकृत्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित्। इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राण प्राणदो वासवानुजः। अपां निधिरधिष्ठान अप्रमत्तप्रतिष्ठितः। स्कन्धस्कन्धधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः। अशोकस्तारणस्तारशूरशौरिर्जनेश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत्। महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह। महीधरो महाभागो वेगवानमिताशनः। उद्भवः क्षोभणदेव श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः। परर्धि परमस्पष्टतुष्टपुष्टशुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवपृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूधर्मयूपो महामुखः। नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्जो महेजश्च क्रतुः सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुवृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम्। अविज्ञाता सहस्रांशु विधाता कृतलक्षणः। गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपो मृतपः सोम पुरुजित् पुरुषत्तमः। विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेधास्वाङ्गो जितकृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः। सुधन्वा खण्डपरशु दारुणो द्रविणप्रदः। दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः। त्रिसामा सामगस्साम निर्वाणं भेषजं भिषक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम्। शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः। श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरश्रेयः श्रीमालोकत्रयाश्रयः। स्वक्षः स्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिछिन्नसंशयः। उदीर्णः सर्वतश्चक्षु अनीशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। कालनेमिनिहावीरः शौरीशूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तकृतागमः। अनिर्देश्य वपुर्विष्णुवीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तवप्रियः स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पुरयिता पुण्यकीर्तिरनामयः। मनोजवः तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः। सत्कति सत्कृति सत्ता सद्बुद्धिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पहा दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्त्यव्यक्तः शतमूर्तिः शताननः। एकोनैकसवः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदी वीरहा विषमशून्यो घृताशीरच्चलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तु तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुवृतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रधो धुम्बरो अश्वच्चाणुरान्ध्रनिषूदनः। सहस्रार्ची सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुबृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशवंशवर्धनः। भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणक्षाम सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाहोर्यः प्रियकृत्प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिहुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात् सनातनत्तमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रकुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणक्षविणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहा रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूप अनन्तश्रीजितमन्युर्भयापहः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवपणः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः। भूर्भुवः स्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः। यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च। आत्मयोनि स्वयं जातो वैखानसामगायनः देवकीनन्दनस्रष्टा क्षितीश पापनाशनः। शङ्खभृनन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुध। सर्वप्रहरणायुध ॐ नमः इति। वनमाली गली शाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वासुदेवभिरक्षतु ॐ नमः इति। भीष्म उवाच। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्। य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तको ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्योधनसमृद्धस्यात् क्षुद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्। भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत्प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवः परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजायते। इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधुतिर्स्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौसचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः। ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानाम् आचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। न ते यान्ति पराभवम् ॐ नमः इति। अर्जुन उवाच। पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानाम् अनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच। यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः। नमोस्त्वन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे। सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। नमः कमलनाभाय नमस्ते जलशायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तु ते। वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कार केशवं प्रति गच्छति। एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरि कुपथं तविजानीयात् गोविन्दरहितागमम्। सर्ववेदेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं तत्फलं समवाप्नोति स्तुत्वा देवं जनार्दनम्। यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति। दह्यन्ते रिपवस्तस्य सौम्या सर्वे सदाग्रहाः विलीयन्ते च पापानि स्तवे यस्मिन् प्रकीर्तिते। येन ध्यातश्रुतो येन येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरा सर्वे समर्चिताः। इह लोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधिते द्वादशां मम सन्निधौ। शनैर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम्। पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत् शिवालये पठे नित्यं तुलसीवनसंस्थितः। नरो मुक्तिमवाप्नोति चक्रपाणेर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति। विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। श्रीवासुदेव नमोऽस्तु ते। ॐ नमः। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन। ॐ नमः। ब्रह्मोवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्द्रा विषण्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः सङ्कीर्त्य नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रिये वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायति समर्पयामि। इति श्रीविष्णो दिव्यसहस्रनामस्तोत्रं सम्पूर्णम्।